सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा इति श्रीमद्भागवत महापुराणं द्वितीयस्कन्धः द्वितीयोऽध्यायः। श्रीशुक उवाच एवं पुरा धारणयात्मयोनिः नष्टां स्मृतिं प्रत्यवरुध्य तुष्टात् तथा ससर्जेतममोघदृष्टिः यथाप्ययात् प्राग्व्यवसाय बुद्धिः शाब्दस्य हि ब्रह्मण एष पन्था यन्नामभिर्ध्यायति धीरपार्थैः परिभ्रमंस्तत्र न विन्दते अर्थान् मायामयी वासनया शयानः। अतः कविर्नाम सुयावधर्थः स्याद् प्रमत्तो व्यवसाय बुद्धिः सिद्धेन्यथार्थेन यतेत तत्र परिश्रमं तत्र समीक्षमानः। सत्यं क्षितो किं कशिपुः प्रयासैः बाहो स्वसिद्धेह्युपबर्हणैः किं सत्यञ्जलौ किं पुरुधान्नपात्र्या दिग्वल्कलाधौ सति किं दुकूलैः क्षीराणि किं पति न सन्ति दिशन्ति भिक्षां नैवाङ्घ्रिपाः प्रभृतः सरितोऽप्यसुष्यन् रुद्धा गुहाः किम् अजितो अवतिनोपसन्नान् कस्माद् भजन्ति कवयो धनदुर्मदान्तान्। एवं स्वचित्ते स्वत एव सिद्ध आत्मा प्रियोऽर्थो भगवान् अनन्तः तं निर्वृतो नियतार्थो भजेत संसारहेतु परमश्च यत्र तस्तां त्वनाधृत्य परानुचिन्तामृते पशुन्न सतीं नाम युञ्ज्यात् पश्यन् जनं पतितं वैतरण्यां स्वकर्मजान् परितापाञ्जुषाणम् केचित् स्वदेहान्तर्हृदयावकाशे प्रादेशमात्रं पुरुषं वसन्तं चतुर्भुजं कञ्चरताङ्गशङ्क कधाधरं धारणया स्मरन्ति प्रसन्नवक्त्रं नलिनायते क्षणं कदम्बकिञ्चल्कपिशङ्गवाससं लसन्महारत्नहिरण्मयाङ्गदं स्फुरन्महारत्नकिरीटकुण्डलम् उन्निद्रहृत्पङ्कजकर्णिकालये योगेश्वरास्थापितपादपल्लवं श्रीलक्ष्मणं कौस्तुभरत्न कन्धरम् अम्लानलक्ष्म्या वनमालयाचितम् विभूषितं मेखलयाङ्गुलीयकैः मगाधनैर्नूपुरकङ्कणादिभिः स्निग्धामलाकुञ्चितनीलकुन्तलैः विरोचमानाननहासपेशलम् अधीनलीलाहसितेक्षणोल्लसद् भ्रूभङ्गसंसूचितभूर्यानुग्रहम् ईक्षेत चिन्तामयं येनम् ईश्वरं यावन्मनोधारणयावतिष्ठते एकैकशोऽङ्गानि धियानुभावयेत् पादादियावद् हसितं गदाभृतः जितं जितं स्थानमपोह्य धारयेत् परं परं शुध्यति दीर्यता यथा यावन्न जायेत परावरेऽस्मिन् विश्वेश्वरे द्रष्टरि भक्तियोगः तावत् स्थवीयः पुरुषस्य रूपं क्रियावसाने प्रयतः स्मरेत स्थिरं सुखं चासनमाश्रितो यतिः यदा जिहासोर्यममङ्गलोकं काले च देशे च मनो न सर्जयेत् प्राणान् नियच्चेन्मनसा जितासुः मनस्वबुद्ध्यामलया नियम्य
क्षेत्रज्ञयेतां निनयेत्तमात्मनि आत्मानमात्मन्यवरुध्य धीरो लब्धोपशान्तिर्विरमेत कृत्यात् न यत्र कालो अनिमिषां परः प्रभुः कुतो नु देवा जगतां ययीशिरे न यत्र सत्त्वं न रजस्तमश्च न वै विकारो न महान् प्रधानं परं पदं वैष्णवमामनन्ति तद् यन्नेति नेतीत्यतदुत्सिसृक्षवः विसृज्य दौरात्म्यमनन्यसौहृदा हृदोपगुह्यार्हपदं पदे पदे इत्थं मुनिस्तु परमेद्व्यवस्थितो विज्ञानदृग्वीर्यसुरन्दिताशयः स्वपार्ष्णिनापीड्य गुदं ततो नीलं स्थानेषु षट्सु नमयेत् जितक्लमः नाभ्यां स्थितं हृद्यधिरोप्य तस्मात् उधानगत्योरसियुन्तं नयेन्मुनिः ततोऽनुसन्धाय धिया मनस्वी स्वतालुमूलं शनकैर्नयेत तस्माद् भ्रुवोरन्तरमुन्नयेत निरुद्धसप्तायतनोऽनुपेक्षः स्थित्वा मुहूर्तार्थमाकुण्ठदृष्टिः निर्भिद्य मूर्धन् विसृजेत् परं गतः यदि प्रयास्यन् नृपपारमेष्यं वैगायसानम् उत यद्विहारम् अष्टाधिपत्यं गुणसन्निवाये सहैव गच्छेन्मनसेन्द्रियैश्च योगेश्वराणां गतिमाहुरन्तः बहिस्त्रिलोक्याः पवनान्तरात्मनां न कर्मभिस्तां गतिमाप्नुवन्ति विद्यातपो योगसमाधिभाजां वैश्वानरं याति विहाय सा गतः सुषुम्नया ब्रह्मपतेन शोचिषा विदूतकल्कोत हरेरुदस्तात् प्रयाति चक्रं नृपशै सुमारम् तद्विश्वनाभिं त्वतिवर्त्य विष्णोः अनीयसा विरजेनात्मनैकः नमस्कृतं ब्रह्मविदाम्बुपैति कल्पायुषो यद्विबुधा रमन्ते अतो अनन्तस्य मुखानलेन दन्दह्यमानं स निरीक्ष्य विश्वं निर्यादिसिद्धेश्वरजुष्टधिष्ण्यं यद्वै पराध्यं तदुपारमेष्ट्यं न यत्र शोको न जरा न मृत्युः नार्तिर्न चोद्वेगरुते कुतश्चित् यच्चित्ततोतः कृपया निधं विदां दुरन्तदुःखप्रभवानुदर्शनात् ततो विशेषं प्रतिपद्य निर्भयः तेनात्मनापो अनलमूर्तिरत्वरन् ज्योतिर्मयो वायुम् उपेत्य काले वाय्वात्मनाकं बृहदात्मलिङ्गम् घ्राणेन गन्धं रसनेन वैरसं रूपं तु दृष्ट्या श्वसनं त्वचैव श्रोत्रेण चोपेत्य नभो गुणत्वं प्राणेन चाकूतिमुपैति योगी स भूतसूक्ष्मेन्द्रियसन्निकर्षं मनोमयं देवमयं विकार्यं संसाद्य गत्या सहतेन याति विज्ञानतत्त्वं गुणसन्निरोधम् तेनात्मनात्मानम् उपैति शान्तम् आनन्दमानन्दमयोऽवसाने एतां गतिं भागवतीं गतो यः स वै पुनर्नेह विषज्जतेङ्ग ये ते श्रुति ते नृपवेदगीते त्वयाभिपृष्टेह सनातने च ये वै पुरा ब्रह्मणाः पृष्टः आराधितो भगवान् वासुदेवः न हि यतोऽन्यः शिवः पन्था विशतः संसृता विह वासुदेवे भगवती भक्तियोगो यतो भवेत् भगवान् ब्रह्मकात्स्न्येन त्रिरन्वीक्ष्य मनीषया
तदत्यवस्यत् कूटस्थो रतिरात्मन्यतो भवेत् भगवान् सर्वभूतेषु लक्षितस्वात्मना हरिः दृश्यैर्बुद्ध्यादिभिर्द्रष्टा लक्षणैरनुमापकैः तस्मात् सर्वात्मना राजन् हरिः सर्वत्र सर्वदा श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यो भगवान् नृणाम् पिबन्ति ये भगवतात्मनः सतां कथामृतं श्रवणपुटेषु संवृतं पुनन्ति ते विषयविदूषिताशयं व्रजन्ति तच्चरणसरोरुहान्तिकम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे पुरुषसंस्थावर्णनं नाम द्वितीयोऽध्यायः। अथ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा।